नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे राजकक्षाणां पतये नमो नमो भुवन्तये पारिवस्कृतायौषधीनां पतये नमो नमः उच्चये देहाय क्रन्दयते बुद्धीनां पतये नमो नमः कृष्णगीताय धावते शक्तीनां पतये नमः नमः सहमानाग्निव्याधिप्रहृन्दानां पतये नमो नमः वत्नेचने गिरिधराजकुलुद्राणां पतये नमो नमः इषुमध्या नन्माविघ्नस्तवो नमो नमः आतन्वानेभ्यः प्रजगदानेभ्यस्तवो नमो नमः आगच्छद्वा विसृजद्वस्तवो नमो नमो श्वद्वा विद्यद्वस्तवो नमो नमः आसीनेभ्यस्तयानेभ्यस्तवो नमो नमः स्वभ्यः जागृतस्तवो नमो नमः कृतस्तवो नमो नमो मृगयुक्तस्वनिभ्यस्तवो नमो नमः स्वभविभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्ताय च नमः कपर्दिने च वित्तकेशाय च शतघन्मने च नमो भिन्दुने च कवचने च नमः कृताय च श्रुतसेनाय च नमो दन्दभ्याय च हनन्त्याय च नमो धृक्मने च नमो धौताय च प्रहिताय च नमो निषङ्गिने च शुभमते च नमस्ते क्लेदवे नमः स्वायुधाय च सुगन्धने च नमः श्रुत्याय च हृद्याय च नमः कात्याय च नमः श्रोत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः श्रोत्याय च वक्याय च नमो वर्ष्याय च वक्याय च नमो वेद्याय च विद्युद्याय च नमः ईन्द्रियाय च तप्याय च नमो वाक्याय च वास्तव्याय च वास्तुपाय च नमः श्रोवाय च रुद्राय च नमः साम्राय च नमः शङ्खाय च पशुपतये च नमः रुद्राय च भीमाय च नमो तथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो भवे च नमः शङ्कराय च नमः शिवाय च शिवधराय च नमः तीर्थ्याय च पूर्व्याय च वाक्याय च वाप्याय च नमः प्रधनाय च वत्सरणाय च नमः आराध्याय च नमः सत्याय च भेद्याय च नमः गत्याय च प्रभाष्याय च नमः यज्ञाय च प्रभद्राय च नमः कृगुंसिलाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः कल्प्याय च नमः काट्याय च कत्वरेष्ठाय च नमो हृदयाय च नयेभ्याय च नमः साधुयाय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च नमः भूत्याय च सूत्याय च नमः पन्त्याय च भग्नसत्याय च नमः अभिप्रदे च नमः आख्यते च प्रख्यते च नमो वक्येभ्यो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो चिन्हकेभ्यो नमः आमीरकेभ्यः द्रावे अन्धसस्पदे दरिद्रनीललोहिता येषां पुरुषाणां येषां पशूनां नाभेस्मारोत्मोदेशां चञ्चनाममते यावे रुद्रशिवा तनो शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति तयानो मृगजीवसे क्षयद्वीराजप्रभरामहेमतिम् कामस्तमसत्तुपते च दत्पते विश्वं भक्तङ्ग्रामे अस्मिन् कलातुरम् प्रधानो विद्योतमामे कृते क्षयद्वीराय नमसा विधेमते यश्चन्द्रलोस्तमनरायिषे पिता तदस्याम अवरुद्रप्रणीतो मानो महान्तमतमानो अध्वकम् मानविक्षन्तमतमानवृक्षितम् मानो विधेपितरम् भवतमातरम् प्रियामानस्तमोरुद्ररीरिजः मानस्तोहे तमजे मानकादुषिमानो गोजुमानो अस्ते शरीरिषः वीरान्मानो रुद्रभामितोर्मते अविष्मन्तो नमसाविधेमते आरात्ते गोप्यौतपूरुषत्वे क्षयद्वीराय शुक्लमस्त्वेते अस्तु
रक्षासनम् अभिजदेव प्रोच्यतातमसत्मयत्यर्गाः सुहेश्वरङ्गद्वसदम् युवानम् मृगन्धीरवाहत्तमुग्रम् स्तवानो अन्यन्ते अस्मन् भवन्ति सेनाः परिणो रुद्रस्य हेतुर्वृलक्तपरिक्लेशस्य दुर्मतिरगाजोः परमे वृक्षादिधन्विधानिप्रत्यन्नदानमाचनभिलोकितविलोकितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोग्यमस्मन्य भवन्तुताः सहस्राणि सहस्रधा भागवोत्तम हेतयः तासामीशानो भगवत्पराचीनाः सहस्राणि सहस्रशो ये रुद्रादिभून्त्याः तेषागुं सहस्रयोजने वदन्त्वानि तत्मसि अस्मिन् महत्तन्नवे अन्तरिक्षे भवा अति नीलग्रीवाशिधिकण्ठाः तत्त्वादाः क्षमाचराः नीलग्रीवाशिधिकण्ठादिवगुं रुद्रावपत्रिताः ये वृक्षेषु उत्तिन्द्रा नीलग्रीवा विलोकिताः ये भूतानामधिपतयो विशिकासक्तभक्तिनः ये अन्येषु वृक्षन् विपात्रेषु विपदोधनानि ये पताम्पतिरक्षरेण भृता यज्ञितः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिनः एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्तिरे तेषागुं सहस्रयोजने वदन्तानि तत्मसे समारुद्रेभ्यो ये पृथिव्यान्ये वर्षविषभस्तेभ्यो दक्षिणादशप्रदेशेदशोऽपि नमस्ते नामृषयन् विष्णो यस्तनो स्वेक्षितम् गम्भे दधामि यं विदामहे सुगन्धिं पुष्टिवर्धनम् कुर्वारुगामि वन्दनाम् मृत्योर्मुक्तेयवामृतात् यो रुद्रो अग्नयो अत्रियवोषधीषयो रुद्रो विश्वादेश तस्मै रुद्राय नमो अस्तु समुच्चयस्तु चक्षुषं वायो विश्वश्चक्रेतिवेशदत्या चक्ष्वा महेशौ मनसाय रुद्रं नमो विद्मेव वसूरं शिवस्य अयं मे हस्त भगवान् मे भगवत्तरः अयं मे विश्वभे एषधोदकं शिवाभिमृतमः ये ते सहस्रमयुतं पासा मृत्योर्मत्यागहन्तरे तान् यज्ञस्य भागयान् सर्वान् नवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते सदाशिवाय श्रीरुद्राय विष्णवे मृत्युर्मे भागे प्राणानां गृन्दिरसिरुद्रो मा विशान्तकः तेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे भागी ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णो सुदोषसेवावच्छन्तु वाग्गिरः दुम्ने प्राजेभिरागतम् वाजस्तमे प्रसवस्तमे प्रियतिस्तमे प्रसिदिस्तमे भीतिस्तमे कृतस्तमे स्वरस्तमे